षोडशसर्गः हेमन्तवर्णनम् पसतस्तस्य तु सुखं राघवस्य महात्मनः शरद्व्यपाये हेमन्तः ऋतुरिष्टप्रवर्तत स कदाचित् प्रभातायां शर्वर्यां रघुनन्दनः प्रययामभिषेकार्थं रम्यां गोदावरीं नदीं प्रह्वत्कलशहस्तस्थं सीतया सह वीर्यवान् पृष्ठतोऽनुव्रजन् भ्राता सौमित्रिरिदमब्रवीत् अयं सकालः सम्प्राप्तः प्रियो यस्ते प्रियं वद अलङ्कृत इवाभाति येन संवत्सरः शुभः निहारपरुषो लोकः पृथिवी सस्यशालिनी जलान्यनुपभोग्यानी सुभगो हव्यवाहनः नवाग्रयण पूजाभिः अभ्यर्च्य पितृदेवताः कृताग्रयण काकाले संतो विगत कल्मषाः प्राज्यकामा जनपदाः सम्पन्नतरगोरसाः विचरन्ति महीपालाः यात्रार्थं विजिगीषवः सेवमाने दृढं सूर्ये दिशमन्तकसेवितां विहीनतिलके वस्त्री नोत्तरादिक्प्रकाशते प्रकृत्या हिमकोशाढ्यः दूरसूर्यश्च साम्प्रतं यथार्थनामा सुव्यक्तं हिमवान् हिमवान् गिरिः अत्यन्तसुखसञ्चाराः मध्याह्ने स्पर्शतः सुखाः दिवसा सुभगादित्याः छायासलिलदुर्भगाः मृदुसूर्यासनीहाराः पटुशीता समारुताः शून्यारण्या हिमद्वस्ताः दिवसा भान्ति साम्प्रतं निवृत्ताकाशशयनाः पुष्यनीता हिमारुणाः शीता वृद्धतरायामाः त्रियामा यान्ति साम्प्रतं रविसङ्क्रान्तसौभाग्यः तुषारावृतमण्डलः निःश्वासान्ध इवादर्शः चन्द्रमान प्रकाशते ज्योत्स्ना तुषारमलिना पौर्णमास्यां न राजते सीतेव जात पश्यामा लक्ष्यते न च शोभते प्रकृत्या शीतलस्पर्शः हिमविद्धश्च साम्प्रतं प्रवाति पश्चिमो वायुः काले द्विगुणशीतलः बाष्पछन्नान्यरण्यानि यवगोधूमवन्ति च शोभन्तेऽभ्युदिते सूर्ये न दग्भिक्रौञ्च सारसैः खर्जूरपुष्पाकृतिभिः शिरोभिः पूर्णतण्डुलैः शोभन्ते किञ्चिदानम्राः शालयः कनकप्रभाः मयूखैरुपसर्पद्भिः हिमनिहारसंवृतैः दूरमभ्युदितः सूर्यः शशाङ्क इव लक्ष्यते अग्राह्य वीर्यपूर्वाग्ने मध्याह्ने स्पर्शतः सुखः संरक्त किञ्चिदा पाण्डुः आतपशोभतेक्षितो अवश्यायनिपातेन किञ्चित् प्रक्लिन्नशाद्बला वनानां शोभते भूमिः निविष्टतरुणातपा
स्पृशं स्तु विपुलं शीतं उदकं द्विरदसुखं अत्यंत त्रिषितो वन्यः प्रतिसंहरते करम् एते हि समुपासीनाः विहगा जलचारिणः नावगाहन्ति सलिलं अप्रगल्भा इवाहवम् अवश्याय तमो नद्धाः निहारतमसावृताः प्रसुप्ता इव लक्ष्यन्ते विपुष्पावनराजयः बाष्पसञ्चन्नसलिलाः ऋतविज्ञेयसारसाः हिमार्द्रवालुकैस्तीरैः सरितो भान्ति साम्प्रतम् तुषारपतना चैव मृदुत्वाद्भास्करस्य च शैत्यादगाग्रस्थमपि प्रायेण रसवज्जलम् जराजर्जरितैः पद्मैः शीर्णकेसरकर्णिकैः नालशेषैर्हिमध्वस्तैः न भान्ति कमलाकराः अस्मिंस्तु पुरुषव्याघ्रः काले दुःखसमन्वितः तपश्चरति धर्मात्मा त्वद्भक्त्या भरतपुरे त्यक्त्वा राज्यं च मानं च भोगांश्च विविधान् बहून् तपस्वी नियताहारः शेते शीते महीतले सोऽपि वेलामिमां नूनम् अभिषेकार्थमुद्यतः मृतप्रकृतिभिर्नित्यं प्रयाति सरयूं नदीम् अत्यन्तसुखसमृद्धः सुकुमारः सुखोचितः कथं न पररात्रेषु सरयूमवगाहते पद्मपत्रे क्षणो वीरः श्यामो निरुदरो महान् धर्मज्ञः सत्यवादी च ह्रीनिषेधो जितेन्द्रियः प्रियाभिभाषी मधुरः दीर्घबाहुररिन्दमः संत्यज्य विविधान् भोगान् आर्यं सर्वात्मनाश्रितः जितस्वर्गस्तव भ्रात्रा भरतेन महात्मना वनस्थमपि तापस्ये यस्त्वामनुविधीयते न पित्रमनुवर्तन्ते मातृकं द्विपदा इति ख्यातो लोकप्रवादोऽयं भरतेनान्यथा कृतः भर्ता दशरथो यस्याः साधुश्च भरतः सुतः कथं नु साम्बा कैकेयी तादृशी क्रूरदर्शिनी इत्येवं लक्ष्मणे वाक्यं स्नेहाद्ब्रुवति धार्मिके परिवादं जनन्यास्तम् असहन् राघवो ब्रवीत् न तेऽम्बा मध्यमातात गर्हितव्या कथञ्चन तामेवेक्ष्वा कुनाथस्य भरतस्य कथां कुरु निश्चितापि हि मे बुद्धिः वनवासे दृढव्रता भरतस्नेहसन्तप्ता बालिशी क्रियते पुनः संस्मराम्यस्य वाक्यानि प्रियाणि मधुराणि च हृद्यान्यमृतकल्पानि मनःप्रह्लादनानि च कदान्वहं समेष्यामि भरतेन महात्मना शत्रुघ्नेन च वीरेण त्वया च रघुनन्दन इत्येवं विलपंस्तत्र प्राप्य गोदावरीं नदीं चक्रेऽभिषेकं काकुत्स्थः सानुजः सह सीतया तर्पयित्वाथ सलिलैः तैः पितॄन् दैवतानि च स्तुवन्ति स्मोदितं सूर्यं देवताश्च समाहिताः
कृताभिषेक सरराज रामः सीता द्वितीय सह लक्ष्मणेन कृताभिषेको गिरिराजपुत्र्या रुद्रसनन्दी भगवानिवेशः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशति सहस्रिकायां संहितायां अरण्यकाण्डे हेमन्तवर्णनं नाम षोडशः सर्गः।